नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्याम जगन्नाथाय ते नमः। नमो नमः। मम नाम ज्योतिरंजना। अहम केंद्रीय संस्कृत विश्वविद्यालयस्य श्री सदाशिव परिसरे शिक्षाचार्य प्रथम वर्षे पठनस्मि। इदानीं मम विषय वर्तते शिक्षायाः उद्देश्यानि। आदौ पश्यामः शिक्षा इत्युक्ते किं न। शिक्षा एका प्रक्रिया, आजीवन प्रचल्यमाना एका प्रक्रिया वर्तते शिक्षा। मानव जीवनस्य जीवनधारणाय यानि मौलिक आवश्यकतानि वर्तन्ते तेषु अन्यतमा वर्तते एषा शिक्षा। शिक्षा भवति मानव जीवनस्य मानदण्डः। शिक्षां विना वयं किमपि कर्तुं न शक्यते। वयं मानवः इति चेत् अस्माकं यत् स्वतन्त्रता वर्तते तद्भवति शिक्षा। मानवः शिक्षा आधारेण स्वकार्यं, स्वचिन्तनं, स्वसाफल्यं प्रकाशयति, वदति च। यदि शिक्षायाः स्वरूपं पश्यामः, शिक्षा इति पदस्य अपरनामं भवति धीः, प्रज्ञा, संवित्, ज्ञानम् इति। तस्य आङ्ग्लरूपं भवति एजुकेशन्। शिक्षायाः महत्त्वविषये यदि वयं चर्चा कुर्मः, तस्य महत्त्वविषये भारतीयाः ये दार्शनिकाः महापुरुषाः सन्ति ते अपि स्वमतं प्रकाशितवन्तः। पुनरपि यानि शास्त्राणि सन्ति तेषु अपि शिक्षायाः महत्त्वविषये बह्व्यः चर्चा जाता। केवल भारतीयाः न अपि पाश्चात्य दार्शनिकाः अपि शिक्षायाः महत्त्वविषये स्वमतं प्रकाशितवन्तः। भारतीयानां ज्ञानपरम्परायां यदि पश्यामः, तैत्तिरीय उपनिषदि उक्तमस्ति सा विद्या या विमुक्तये। सा भवति विद्या या अस्माकं कृते मुक्तिं प्रददाति अथवा मुक्तिमार्गं प्रदर्शयति। पुनः विवेकानन्दमहोदयेन उक्तं मानव अंतर्निहित पूर्णताया अभिव्यक्तिरेव शिक्षा। पाश्चात्य दार्शनिकेषु महोदय अरस्तु महोदयेन उक्तं स्वस्थे शरीरे स्वस्थं मनः नाम शिक्षा। तर्हि शिक्षायाः उद्देश्यानि पश्यामः। आदौ शिक्षायाः उद्देश्यं वा उद्देश्यानि द्विधा विभज्यते। पारम्परिकोद्देश्यानि, आधुनिकानि उद्देश्यानि। पारम्परिक यानि उद्देश्यानि वर्तन्ते तस्य प्रमुख उद्देश्यं वर्तते। नैकाः उद्देश्यानि वर्तन्ते परन्तु तेषु प्रमुख उद्देश्यानि चर्चा कुर्मः तस्य उपरि। आदौ भवति ज्ञानप्राप्तिः। न भारतीयानां चिन्तनं तदनुसारं शिक्षायाः प्रमुखलक्ष्यं वर्तते ज्ञानप्राप्तिः। अनन्तरं मोक्षप्राप्तिः। मानवजीवनस्य चरमनिष्कर्षं यत् वर्तते मोक्षप्राप्तिः। यत् प्राप्ति अनन्तरं किमपि प्राप्तुम् इच्छा न स्यात्। अनन्तरं प्रमुख उद्देश्यं वर्तते पारंपरिक ये उद्देश्यानि सन्ति तेषु अन्यतमः वर्तते सच्चरित्र निर्माणं। वयं मानवाः समाजे निवसामः। अस्माकं पार्श्वे किमपि साधनानि भवन्तु परन्तु यदि चरित्रं शुद्धं न भवति तर्हि समाजे अस्माकं सर्वदा तिरस्कारं निराधारं भवति एव। तर्हि शिक्षायाः अन्यतमं लक्ष्यं पारंपरिक उद्देश्यानि इव यद् वर्तन्ते तेषु अन्यतमाः वर्तन्ते शुद्धचरित्रनिर्माणम्। अनन्तरं वर्तते आध्यात्मिकतायाः
विकासः। आध्यात्मिकता नाम आत्मकल्याणस्य यानि मार्गं यत् मार्गं वर्तते तदपि प्रदर्शयति अस्माकं शिक्षा। अनन्तरं यानि लक्ष्यानि वर्तन्ते तेषु भवति आश्रमजीवनस्य परिपालनं वा आश्रमधर्मस्य विकासाय शिक्षा प्रमुख उद्देश्यम् एतद् वर्तते अपि। भारतीयज्ञानपरम्परायां ये आश्रमव्यवस्था अस्माकं भारतीयानां वर्तते, जन्मतः प्रथम 25 वर्षपर्यन्तं ब्रह्मचर्याश्रम, अनन्तरं द्वितीय 25 वर्षाणि यानि वर्तन्ते तत्र भवति गृहस्थाश्रम, तृतीय 25 वर्षाणि यानि विद्यन्ते तद्भवति वानप्रस्थाश्रम, एवं 57 वर्षात् अनन्तरं 100 वर्षं पर्यन्तं यद्वर्तते 25 वर्षाणि तद्भवति सन्यासाश्रम। तस्य परिपालनं, तस्य स्वरूपं यत् सर्वं शिक्षा ददाति यस्य उपरि शिक्षा। अनन्तरं अत्यन्तं गुरुत्वपूर्णं उद्देश्यं वर्तते अस्माकं पारम्परिक उद्देश्येषु यद्भवति ऋणत्रयस्य परिशोधः वा ऋणत्रयस्य सिद्धान्तः इति वक्तुं शक्यते। ऋणत्रयस्य इत्युक्ते किं? ऋणत्रयस्य इत्युक्ते पितृऋण, देवऋण, ऋषिऋण, तस्य उपरि अग्रे चर्चा कुर्मः। इदानीं पश्यामः आधुनिकानि उद्देश्यानि। आधुनिकानि उद्देश्यानि यानि वर्तन्ते तस्य भागचतुष्टयं रूपेण विभज्यन्ते। आदौ वैयक्तिक उद्देश्यानि, अनन्तरं सामाजिक उद्देश्यानि, अनन्तरं राष्ट्रीय उद्देश्यानि, अनन्तरं आन्तर्जातिक उद्देश्यानि। पुनः वैयक्तिक उद्देश्यानि द्विधा विभज्यन्ते। आत्माभिव्यक्ति, आत्मानुभूतिरूपेण द्विधा विभज्यन्ते। अस्तु, पुनर्मिलामः। नमो नमः।